ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हर्तिवन्तो स्तूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितः स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 14 पाठः गतपाठः प्रवृत्तः। अस्मिन् 14 पाठे आदौ तावत् वयं यम च परिवेषणे इति धातोः रूपाणि उक्तवन्तः। विगतपाठे एव अस्य धातोः आरम्भः जातः, तदा सैद्धान्तिकः विषयः चर्चितः। गतपाठे तु अस्य सर्वाणि रूपाणि उक्तानि। तदनन्तरं चः परिकल्पने चप इत्येके पठन्ति एतं धातुं, रः त्यागे बलप्राणने चियचयने एते धातवः पठिताः। चियधातोः विषये तत्र चिस्फुरोर्णम् इति कश्चन विशेषः अस्माभिः दृष्टः। चिस्फुरोः णौ परतः आत्वं वा भवति इत्युक्तं। तर्हि आत्वपक्षे तत्र पुगागमव्यवस्था अपि दृष्टा। अर्ति ह्रीव्लीरी क्नुयि क्ष्मा यातां पुङ्णौ इत्यनेन सूत्रेण एतेषाम् अर्त्यादीनां पुग् आगमः भवति णौ परतः इति सूत्रस्य अर्थः दृष्टः। चपयति चययति इत्यादीनि उदाहरणानि साधितानि। प्रकृते कश्चन सिद्धान्तः पठितः यत् नान्ये मितो अहेतौ इति गणसूत्रम्। अहेतौ स्वार्थेणिति ज्ञपादिभ्यः अन्ये मितः न स्युः, तेन शमादीनाम् अमन्तत्वप्रयुक्तं मित्वं न। अमन्तत्वप्रयुक्तं नाम तदेव जनीजृषक्नसुरञ्जो मन्ताश्च इति गणसूत्रं बुहादौ यत् पठितं तद्वारा इति भावः। ततः घट्टचलने इति धातुः अस्माभिः पठितुमारब्धः। अस्य घट्टचलने इति धातोः लट आरभ्य लुडन्तानि रूपाणि अस्माभिः, नाम लुट्लकारं यावत् रूपाणि अस्माभिः साधितानि। अधुना तावत् अस्माभिः अग्रे अस्य धातोः रूपाणि साधनीयानि सन्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तेनेति अहेतौ स्वार्थेणिचि इत्यादिना अहेतावित्यस्य व्याख्यानं स्वार्थेणिचीति तेनेति ज्ञपादिचियन्तव्यतिरिक्तचुरादीनां मित्वनिषेधेन इत्यर्थः। शमादीनामिति शम आलोचने अमरोगे इत्यादीनाम् अग्रे चुरादौ पठिष्यमाणानाम् इत्यर्थः। अमन्तत्वेति जनीजृष क्वनु क्नसुरञ्जोमन्ताश्च इति अमन्तत्वनिमित्तकमित्यर्थः इति एतावत्पर्यन्तश्च भागः व्याख्यायाः अस्माभिः पठितः। अयं 14 पाठः प्रवृत्तः। अधुना अस्मत्क्रमे चुरादिप्रकरणस्यास्य 15 पाठः तत्र आरब्धः भवति। अस्मिन् 15 पाठे वयं घट्टचलने इति धातोः लृट आरभ्य रूपाणि वदामः। लृटि परस्मैपदपक्षे तत्र घट्टयिष्यति घट्टयिष्यतः घट्टयिष्यन्ति घट्टयिष्यसि घट्टयिष्यथः घट्टयिष्यथ घट्टयिष्यामि घट्टयिष्यावः घट्टयिष्यामः इति इमानि रूपाणि भवन्ति आत्मनेपदपक्षे।
घट्टयिष्यते घट्टयिष्येते घट्टयिष्यन्ते घट्टयिष्यसे घट्टयिष्येथे घट्टयिष्यद्भे घट्टयिष्ये घट्टयिष्यावहे घट्टयिष्यामहे। लोटि परस्मैपदपक्षे घट्टयतु घट्टयतात् घट्टयतां घट्टयन्तु घट्टय घट्टयतात् घट्टयतं घट्टयत घट्टयानि घट्टयाव घट्टयाम। आत्मनेपदपक्षे घट्टयतां घट्टयेतां घट्टयन्तां घट्टयस्व घट्टयेथां घट्टयध्वं घट्टयै घट्टयावहै घट्टयामहै। लङि परस्मैपदपक्षे अघट्टयत् अघट्टयताम् अघट्टयन् अघट्टयः अघट्टयतम् अघट्टयत अघट्टयम् अघट्टयाव अघट्टयाम। आत्मनेपदपक्षे अघट्टयत अघट्टयेताम् अघट्टयन्त अघट्टयथाः अघट्टयेथाम् अघट्टयध्वम् अघट्टये अघट्टयावहि अघट्टयामहि। ततः विधिलिङि परस्मैपदपक्षे घट्टयेत घट्टयेतां घट्टयेयुः घट्टयेः घट्टयेतं घट्टयेत घट्टयेयं घट्टयेव घट्टयेम। आत्मनेपदपक्षे घट्टयेत घट्टयेयातां घट्टयेरन् घट्टयेथाः घट्टयेयाथां घट्टयेध्वं घट्टयेय घट्टयेवहि घट्टयेमहि। ततः आशीलिङि परस्मैपदपक्षे घट्यात् घट्यास्तां घट्यासुः घट्याः घट्यास्तं घट्यास्त घट्यासं घट्यास्व घट्यास्म। आत्मनेपदपक्षे घट्टयीशीष्ट घट्टयीषीयास्तां घट्टयीषीरन् घट्टयीशीष्ठाः घट्टयीषीयास्तां घट्टयीषीध्वं घट्टयीषीय घट्टयीषीवहि घट्टयीषीमहि। ततः लुङि परस्मैपदपक्षे अजघट्टत् अजघट्टताम् अजघट्टन् अजघट्टः अजघट्टतम् अजघट्टत अजघट्टम् अजघट्टाव अजघट्टाम। आत्मनेपदपक्षे अजघट्टत अजघट्टेताम् अजघट्टन्त अजघट्टथाः अजघट्टेथाम् अजघट्टध्वम् अजघट्टे अजघट्टावहि अजघट्टामहि। लृङि परस्मैपदपक्षे अघट्टयिष्यत् अघट्टयिष्यताम् अघट्टयिष्यन् अघट्टयिष्यः अघट्टयिष्यतम् अघट्टयिष्यत अघट्टयिष्यम् अघट्टयिष्याव अघट्टयिष्याम। आत्मनेपदपक्षे अघट्टयिष्यत अघट्टयिष्येताम् अघट्टयिष्यन्त अघट्टयिष्यथाः अघट्टयिष्येथाम् अघट्टयिष्यध्वम् अघट्टयिष्ये अघट्टयिष्यावहि अघट्टयिष्यामहि। तदनन्तरम् अग्रे धातुः भवति मुस्तसङ्घाते। सङ्घातः सङ्घातो नाम समूहः समूहकरणं तादृशे अर्थे अयं धातुः भवति। सकर्मकः एव अस्ति अस्य। आम् लटि परस्मैपदपक्षे तत्र रूपाणि भवन्ति। आम् ण्यन्तः धातुः मुस्ति इति जायते एवं खलु। अतः लटि परस्मैपदे मुस्तयति मुस्तयतः मुस्तयन्ति मुस्तयसि मुस्तयथः मुस्तयथ मुस्तयामि मुस्तयावः मुस्तयामः। आत्मनेपदपक्षे मुस्तयते मुस्तयेते मुस्तयन्ते मुस्तयसे मुस्तयेथे मुस्तयध्वे मुस्तये मुस्तयावहे मुस्तयामहे। लिटि परस्मैपदपक्षे मुस्तयान् चकार मुस्तयान् चक्रतुः मुस्तयान् चक्रुः मुस्तयान् चकर्थ मुस्तयान् चक्रथुः मुस्तयान् चक्र मुस्तयान् चकार मुस्तयान् चकर मुस्तयान् चकृव मुस्तयान् चकृम। भुवः अनुप्रयोगे मुस्तयां बभूव मुस्तयां बभूवतुः मुस्तयां बभूवुः मुस्तयां बभूविथ मुस्तयां बभूवथुः मुस्तयां बभूव मुस्तयां बभूव मुस्तयां बभूविव मुस्तयां बभूविम। असः अनुप्रयोगे मुस्तयामास मुस्तयामासतुः मुस्तयामासुः मुस्तयामासिथ मुस्तयामासथुः मुस्तयामास मुस्तयामास मुस्तयामासिव मुस्तयामासिम। ततः आत्मनेपदपक्षे मुस्तयान् चक्रे मुस्तयान् चक्राते मुस्तयान् चक्रिरे मुस्तयान् चकृषे मुस्तयान् चक्राथे मुस्तयान् चकृड्वे मुस्तयान् चक्रे मुस्तयान् चकृवहे मुस्तयान् चकृमहे। ततः लुटि परस्मैपदपक्षे मुस्तयिता मुस्तयितारौ मुस्तयितारः मुस्तयितासि मुस्तयितास्तः मुस्तयितास्थ
मुस्तयितास्मि मुस्तयितास्वः मुस्तयितास्मः। आत्मनेपदपक्षे मुस्तयिता मुस्तयितारौ मुस्तयितारः मुस्तयितासे मुस्तयितासाथे मुस्तयिताध्वे मुस्तयिताहे मुस्तयितास्वहे मुस्तयितास्महे। ततः लृटि परस्मैपदपक्षे मुस्तयिष्यति मुस्तयिष्यतः मुस्तयिष्यन्ति मुस्तयिष्यसि मुस्तयिष्यथः मुस्तयिष्यथ मुस्तयिष्यामि मुस्तयिष्यावः मुस्तयिष्यामः। आत्मनेपदपक्षे मुस्तयिष्यते मुस्तयिष्येते मुस्तयिष्यन्ते मुस्तयिष्यसे मुस्तयिष्येथे मुस्तयिष्यध्वे मुस्तयिष्ये मुस्तयिष्यावहे मुस्तयिष्यामहे। ततः लोटि परस्मैपदपक्षे मुस्तयतु मुस्तयतात् मुस्तयतां मुस्तयन्तु मुस्तय मुस्तयतात् मुस्तयतं मुस्तयत मुस्तयानि मुस्तयाव मुस्तयाम। आत्मनेपदपक्षे मुस्तयतां मुस्तयेतां मुस्तयन्तां मुस्तयस्व मुस्तयेथां मुस्तयध्वं मुस्तयै मुस्तयावहै मुस्तयामहै। लङि परस्मैपदपक्षे अमुस्तयत् अमुस्तयताम् अमुस्तयन् अमुस्तयः अमुस्तयतम् अमुस्तयत अमुस्तयम् अमुस्तयाव अमुस्तयाम। आत्मनेपदपक्षे अमुस्तयत अमुस्तयेताम् अमुस्तयन्त अमुस्तयथाः अमुस्तयेथाम् अमुस्तयध्वम् अमुस्तये अमुस्तयावहि अमुस्तयामहि। ततः लिङि परस्मैपदपक्षे मुस्तयेत् मुस्तयेतां मुस्तयेयुः मुस्तयेः मुस्तयेतं मुस्तयेत मुस्तयेयं मुस्तयेव मुस्तयेम। आत्मनेपदपक्षे मुस्तयेत मुस्तयेयातां मुस्तयेरन् मुस्तयेथाः मुस्तयेयाथां मुस्तयेध्वं मुस्तयेय मुस्तयेवहि मुस्तयेमहि। आशीर्लिङि परस्मैपदपक्षे मुस्त्यात् मुस्त्यास्तां मुस्त्यासुः मुस्त्याः मुस्त्यास्तं मुस्त्यास्त मुस्त्यासं मुस्त्यास्व मुस्त्यास्म। आत्मनेपदपक्षे मुस्तयिशीष्ट मुस्तयिषीयास्तां मुस्तयिषीरन् मुस्तयिशीष्ठाः मुस्तयिषीयास्थां मुस्तयिषीध्वं मुस्तयिषीय मुस्तयिषीवहि मुस्तयिषीमहि। ततः लुङि परस्मैपदपक्षे अमुमुस्तत् अमुमुस्तत् अमुमुस्तताम् अमुमुस्तन् अमुमुस्तः अमुमुस्ततम् अमुमुस्तत अमुमुस्तम् अमुमुस्ताव अमुमुस्ताम। आत्मनेपदपक्षे अमुमुस्तत अमुमुस्तेताम् अमुमुस्तन्त अमुमुस्तथाः अमुमुस्तेथाम् अमुमुस्तध्वम् अमुमुस्ते अमुमुस्तावहि अमुमुस्तामहि। ततः लृङि परस्मैपदपक्षे अमुस्तयिष्यत् अमुस्तयिष्यताम् अमुस्तयिष्यन् अमुस्तयिष्यः अमुस्तयिष्यतम् अमुस्तयिष्यत अमुस्तयिष्यम् अमुस्तयिष्याव अमुस्तयिष्याम। आत्मनेपदपक्षे अमुस्तयिष्यत अमुस्तयिष्येताम् अमुस्तयिष्यन्त अमुस्तयिष्यथाः अमुस्तयिष्येथाम् अमुस्तयिष्यध्वम् अमुस्तयिष्ये अमुस्तयिष्यावहि अमुस्तयिष्यामहि। ततः अग्रिमः धातुः भवति खटसंवरणे संवरणार्थकः एषः धातुः भवति। आच्छादनम् इत्यर्थः अथवा गोपनं। तत्र लटि परस्मैपदपक्षे अत्र अण्यन्तः खट्टि इति जायते धातुः। अतः लटि परस्मैपदपक्षे खट्टयति खट्टयतः खट्टयन्ति खट्टयसि खट्टयत्थः खट्टयथ खट्टयामि खट्टयावः खट्टयामः। आत्मनेपदपक्षे खट्टयते खट्टयेते खट्टयन्ते खट्टयसे खट्टयेथे खट्टयध्वे खट्टये खट्टयावहे खट्टयामहे। लीटि परस्मैपदपक्षे खट्टयाञ्चकार खट्टयाञ्चक्रतुः खट्टयाञ्चक्रुः खट्टयाञ्चकर्थ खट्टयाञ्चकृथुः खट्टयाञ्चक्र खट्टयाञ्चकार खट्टयाञ्चकर खट्टयाञ्चकृभ खट्टयाञ्चकृम। ततः भुवः अनुप्रयोगे खट्टयां बभूव खट्टयां बभूवतुः खट्टयां बभूवुः खट्टयां बभूविथ खट्टयां बभूवथुः खट्टयां बभूव खट्टयां बभूव खट्टयां बभूविव खट्टयां बभूविम। आत्मनेपदपक्षे नैव असः अनुप्रयोगे खट्टयामास खट्टयामासतुः खट्टयामासुः खट्टयामासिथ खट्टयामासथुः खट्टयामास खट्टयामास खट्टयामासिव खट्टयामासिम। आत्मनेपदपक्षे खट्टयाञ्चक्रे खट्टयाञ्चक्राते खट्टयाञ्चक्रिरे खट्टयाञ्चकृषे खट्टयाञ्चक्राथे खट्टयाञ्चकृढ्ढे खट्टयाञ्चक्रे खट्टयाञ्चकृवहे खट्टयाञ्चकृमहे।
ततः लुटिपरस्मैपदपक्षे खट्टयिता खट्टयितारौ खट्टयितारः खट्टयितासि खट्टयितास्थः खट्टयितास्था खट्टयितास्मि खट्टयितास्वः खट्टयितास्मः। आत्मनेपदपक्षे खट्टयिता खट्टयितारौ खट्टयितारः खट्टयितासे खट्टयितासाथे खट्टयिताध्ये खट्टयिताहे खट्टयितास्वहे खट्टयितास्महे। ततः लृटिपरस्मैपदपक्षे खट्टयिष्यति खट्टयिष्यतः खट्टयिष्यन्ति खट्टयिष्यसि खट्टयिष्यत्थः खट्टयिष्यथः खट्टयिष्यामि खट्टयिष्यावः खट्टयिष्यामः। आत्मनेपदपक्षे खट्टयिष्यते खट्टयिष्येते खट्टयिष्यन्ते खट्टयिष्यसे खट्टयिष्येथे खट्टयिष्यद्वे खट्टयिष्ये खट्टयिष्यावहे खट्टयिष्यामहे। ततः लोटिपरस्मैपदपक्षे खट्टयतु खट्टयतात् खट्टयतां खट्टयन्तु खट्टय खट्टयतात् खट्टयतं खट्टयत खट्टयानि खट्टयाव खट्टयाम। आत्मनेपदपक्षे खट्टयतां खट्टयेतां खट्टयन्तां खट्टयस्व खट्टयेथां खट्टयध्वं खट्टयै खट्टयावहै खट्टयामहै। ततः लङिपरस्मैपदपक्षे अखट्टयत् अखट्टयताम् अखट्टयन् अखट्टयः अखट्टयतम् अखट्टयत अखट्टयम् अखट्टयाव अखट्टयाम। आत्मनेपदपक्षे अखट्टयता अखट्टयेताम् अखट्टयन्त अखट्टयथाः अखट्टयेथाम् अखट्टयध्वम् अखट्टये अखट्टयावहि अखट्टयामहि। विधिलिङ्गिपरस्मैपदपक्षे खट्टयेत् खट्टयेतां खट्टयेयुः खट्टयेः खट्टयेतं खट्टयेत खट्टयेयं खट्टयेव खट्टयेम। आत्मनेपदपक्षे खट्टयेत खट्टयेयातां खट्टयेरन् खट्टयेथाः खट्टयेयाथां खट्टयेध्वं खट्टयेय खट्टयेवहि खट्टयेमहि। ततः लुङिपरस्मैपदपक्षे खट्यात् खट्यास्तां खट्यासुः खट्याः खट्यास्तं खट्यास्ता खट्यासं खट्यास्व खट्यास्म। आत्मनेपदपक्षे खट्टयिशीष्ट खट्टयिषीयास्तां खट्टयिषीरन् खट्टयिशीष्ठाः खट्टयिषीयास्थां खट्टयिषीढ्वं खट्टयिषीय खट्टयिषीवहि खट्टयिषीमहि। ततः लुङिपरस्मैपदपक्षे अचखट्टत् अचखट्टताम् अचखट्टन् अचखट्टः अचखट्टतम् अचखट्टत अचखट्टम् अचखट्टाव अचखट्टाम। आत्मनेपदपक्षे अचखट्टत अचखट्टेताम् अचखट्टन्त अचखट्टथाः अचखट्टेथाम् अचखट्टध्वम् अचखट्टे अचखट्टावहि अचखट्टामहि। ततः लृङिपरस्मैपदपक्षे अखट्टयिष्यत् अखट्टयिष्यताम् अखट्टयिष्यन् अखट्टयिष्यः अखट्टयिष्यतम् अखट्टयिष्यत अखट्टयिष्यम् अखट्टयिष्याव अखट्टयिष्याम। ततः आत्मनेपदपक्षे लृङि अखट्टयिष्यत अखट्टयिष्येताम् अखट्टयिष्यन्त अखट्टयिष्यथाः अखट्टयिष्येथाम् अखट्टयिष्यध्वम् अखट्टयिष्ये अखट्टयिष्यावहि अखट्टयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे षट्टस्फिट्टच्चुबिहिंसायाम् एते त्रयः धातवः वर्तन्ते। तत्र षट्ट इत्यस्य रूपाणि आदौ वदेम। णिचि सति षट्टि इति धातुः अत्र भवति। अतः लटिपरस्मैपदे षट्टयति षट्टयतः षट्टयन्ति षट्टयसि षट्टयत्थः षट्टयथ षट्टयामि षट्टयावः षट्टयामः। आत्मनेपदपक्षे नैव शोपदेशोऽपि एषः। अतः धात्वादेशः सः इत्यनेन षकारस्य सत्वमपि अत्र द्रष्टव्यम्। अतः सट्टयति सट्टयतः सट्टयन्ति सट्टयसि सट्टयत्थः सट्टयथ सट्टयामि सट्टयावः सट्टयामः। आत्मनेपदपक्षे सट्टयते सट्टयेते सट्टयन्ते सट्टयसे सट्टयेथे सट्टयध्वे सट्टये सट्टयावहे सट्टयामहे। लिटि परस्मैपदपक्षे सट्टयाञ्चकार सट्टयाञ्चकृतुः सट्टयाञ्चक्रुः सट्टयाञ्चकर्थ सट्टयाञ्चकृतुः सट्टयाञ्चक्र सट्टयाञ्चकार सट्टयाञ्चकर सट्टयाञ्चकृप सट्टयाञ्चकृम। असः अनुप्रयोगे सट्टयां बभूव सट्टयां भुवः अनुप्रयोगे सट्टयां बभूव सट्टयां बभूवतुः सट्टयां बभूवुः सट्टयां बभूविथ सट्टयां बभूवत्थुः सट्टयां बभूव सट्टयां बभूव सट्टयां बभूविव सट्टयां बभूविम। असः अनुप्रयोगे सट्टयामास सट्टयामासतुः सट्टयामासुः
सट्टयामासिथ सट्टयामासथुः सट्टयामास सट्टयामास सट्टयामासिव सट्टयामासिम। तदनन्तरम् आत्मनेपदपक्षे सट्टयाञ्चक्रे सट्टयाञ्चक्राते सट्टयाञ्चक्रिरे सट्टयाञ्चकृषे सट्टयाञ्चक्राथे सट्टयाञ्चकृड्भे सट्टयाञ्चक्रे सट्टयाञ्चकृवहे सट्टयाञ्चक्रिमहे। लुटिपरस्मैपदपक्षे सट्टयिता सट्टयितारौ सट्टयितारः सट्टयितासि सट्टयितास्थः सट्टयितास्था सट्टयितास्मि सट्टयितास्वः सट्टयितास्मः। आत्मनेपदपक्षे सट्टयिता सट्टयितारौ सट्टयितारः सट्टयितासे सट्टयितासाथे सट्टयिताध्वे सट्टयिताहे सट्टयितास्वहे सट्टयितास्महे। लृट्लकारे परस्मैपदपक्षे सट्टयिष्यति सट्टयिष्यतः सट्टयिष्यन्ति सट्टयिष्यसि सट्टयिष्यत्थः सट्टयिष्यथः सट्टयिष्यामि सट्टयिष्यावः सट्टयिष्यामः। आत्मनेपदपक्षे सट्टयिष्यते सट्टयिष्येते सट्टयिष्यन्ते सट्टयिष्यसे सट्टयिष्येथे सट्टयिष्यध्वे सट्टयिष्ये सट्टयिष्यावहे सट्टयिष्यामहे। लोटिपरस्मैपदपक्षे सट्टयतु सट्टयतात् सट्टयतां सट्टयन्तु सट्टय सट्टयतात् सट्टयतं सट्टयत सट्टयानि सट्टयाव सट्टयाम। आत्मनेपदपक्षे सट्टयतां सट्टयेतां सट्टयन्तां सट्टयस्व सट्टयेथां सट्टयध्वं सट्टयै सट्टयावहै सट्टयामहै। लङिपरस्मैपदपक्षे असट्टयत् असट्टयताम् असट्टयन् असट्टयः असट्टयतम् असट्टयत असट्टयन् असट्टयाव असट्टयाम। आत्मनेपदपक्षे असट्टयत असट्टयेताम् असट्टयन्त असट्टयथाः असट्टयेथाम् असट्टयध्वम् असट्टये असट्टयावहि असट्टयामहि। ततः विधिलिङ्गिपरस्मैपदपक्षे सट्टयेत् सट्टयेतां सट्टयेयुः सट्टयेः सट्टयेतं सट्टयेत सट्टयेयं सट्टयेव सट्टयेम। आत्मनेपदपक्षे सट्टयेत सट्टयेयातां सट्टयेनन् सट्टयेथाः सट्टयेयाथां सट्टयेध्वं सट्टयेय सट्टयेवहि सट्टयेमहि। आश्रितलिङ्गिपरस्मैपदपक्षे सट्यात् सट्यास्तां सट्यासुः सट्याः सट्यास्तं सट्यास्त सट्यासं सट्यास्व सट्यास्म। आत्मनेपदपक्षे सट्टयिषीष्ट सट्टयिषीयास्तां सट्टयिषीरन् सट्टयिषीष्ठाः सट्टयिषीयास्थां सट्टयिषीढ्वं सट्टयिषीय सट्टयिषीवहि सट्टयिषीमहि। लुङिपरस्मैपदपक्षे अससट्टत् अससट्टताम् अससट्टन् अससट्टः अससट्टतम् अससट्टत अससट्टम् अससट्टाव अससट्टाम। आत्मनेपदपक्षे अससट्टत अससट्टेताम् अससट्टन्त अससट्टथाः अससट्टेथाम् अससट्टध्वम् अससट्टे अससट्टावहि अससट्टामहि। लृङिपरस्मैपदपक्षे असट्टयिष्यत् असट्टयिष्यताम् असट्टयिष्यन् असट्टयिष्यः असट्टयिष्यतम् असट्टयिष्यत असट्टयिष्यम् असट्टयिष्याव असट्टयिष्याम। आत्मनेपदपक्षे असट्टयिष्यत असट्टयिष्येताम् असट्टयिष्यन्त असट्टयिष्यथाः असट्टयिष्येथाम् असट्टयिष्यध्वम् असट्टयिष्ये असट्टयिष्यावहि असट्टयिष्यामहि। अग्रिमः स्फिट्ट इति धातुः वर्तते। अयम् ण्यन्तः सन् स्फिट्टि इति सम्पद्यते। अतः अस्य रूपाणि कथयामः। लटिपरस्मैपदपक्षे स्फिट्टयति स्फिट्टयतः स्फिट्टयन्ति स्फिट्टयसि स्फिट्टयत्थः स्फिट्टयथ स्फिट्टयामि स्फिट्टयावः स्फिट्टयामः। आत्मनेपदपक्षे स्फिट्टयते स्फिट्टयेते स्फिट्टयन्ते स्फिट्टयसे स्फिट्टयेथे स्फिट्टयध्वे स्फिट्टये स्फिट्टयावहे स्फिट्टयामहे। ततः लिटिपरस्मैपदपक्षे स्फिट्टयाञ्चकार स्फिट्टयाञ्चकृतुः स्फिट्टयाञ्चक्रुः स्फिट्टयाञ्चकर्थ स्फिट्टयाञ्चकृतुः स्फिट्टयाञ्चक्र स्फिट्टयाञ्चकार स्फिट्टयाञ्चकर स्फिट्टयाञ्चकृव स्फिट्टयाञ्चकृम। भुवः अनुप्रयोगे स्फिट्टयां बभूव स्फिट्टयां बभूवतुः स्फिट्टयां बभूवुः स्फिट्टयां बभूविथ स्फिट्टयां बभूवथुः स्फिट्टयां बभूव स्फिट्टयां बभूव स्फिट्टयां बभूविव स्फिट्टयां बभूविम। आत्मनेपदपक्षे
स्फिट्टयां नैव असः अनुप्रयोगे स्फिट्टयामास स्फिट्टयामासतुः स्फिट्टयामासुः स्फिट्टयामासिथ स्फिट्टयामासतुः स्फिट्टयामास स्फिट्टयामास स्फिट्टयामासिव स्फिट्टयामासिम। ततः तत्र आत्मनेपदपक्षे स्फिट्टयां चक्रे स्फिट्टयां चक्राते स्फिट्टयां चक्रिरे स्फिट्टयां चक्रुषे स्फिट्टयां चक्राथे स्फिट्टयां चक्रुड्ढे स्फिट्टयां चक्रे स्फिट्टयां चक्रुवहे स्फिट्टयां चक्रुमहे। ततः लुटिपरस्मैपदपक्षे स्फिट्टयिता स्फिट्टयितारौ स्फिट्टयितारः स्फिट्टयितासि स्फिट्टयितास्थः स्फिट्टयितास्थ स्फिट्टयितास्मि स्फिट्टयितास्वः स्फिट्टयितास्मः। आत्मनेपदपक्षे स्फिट्टयिता स्फिट्टयितारौ स्फिट्टयितारः स्फिट्टयितासे स्फिट्टयितासाथे स्फिट्टयिताध्वे स्फिट्टयिताहे स्फिट्टयितास्वहे स्फिट्टयितास्महे। ततः लृटिपरस्मैपदपक्षे स्फिट्टयिष्यति स्फिट्टयिष्यतः स्फिट्टयिष्यन्ति स्फिट्टयिष्यसि स्फिट्टयिष्यथः स्फिट्टयिष्यथः स्फिट्टयिष्यामि स्फिट्टयिष्यावः स्फिट्टयिष्यामः। आत्मनेपदपक्षे स्फिट्टयिष्यते स्फिट्टयिष्येते स्फिट्टयिष्यन्ते स्फिट्टयिष्यसे स्फिट्टयिष्येथे स्फिट्टयिष्यध्वे स्फिट्टयिष्ये स्फिट्टयिष्यावहे स्फिट्टयिष्यामहे। ततः लोटिपरस्मैपदपक्षे स्फिट्टयतु स्फिट्टयतात् स्फिट्टयतां स्फिट्टयन्तु स्फिट्टय स्फिट्टयतात् स्फिट्टयतं स्फिट्टयता स्फिट्टयानि स्फिट्टयाव स्फिट्टयाम। आत्मनेपदपक्षे स्फिट्टयतां स्फिट्टयेतां स्फिट्टयन्तां स्फिट्टयस्व स्फिट्टयेथां स्फिट्टयध्वं स्फिट्टयै स्फिट्टयावहै स्फिट्टयामहै। ततः लुङिपरस्मैपदपक्षे लङिपरस्मैपदपक्षे अस्फिट्टयत् अस्फिट्टयताम् अस्फिट्टयन् अस्फिट्टयः अस्फिट्टयतम् अस्फिट्टयता अस्फिट्टयन् अस्फिट्टयाव अस्फिट्टयाम। आत्मनेपदपक्षे अस्फिट्टयता अस्फिट्टयेताम् अस्फिट्टयन्त अस्फिट्टयथाः अस्फिट्टयेथाम् अस्फिट्टयध्वम् अस्फिट्टये अस्फिट्टयावहि अस्फिट्टयामहि। विधिलिङ्गिपरस्मैपदपक्षे स्फिट्टयेत् स्फिट्टयेयातां स्फिट्टयेतां स्फिट्टयेयुः स्फिट्टयेः स्फिट्टयेतं स्फिट्टयेत स्फिट्टयेयं स्फिट्टयेव स्फिट्टयेम। आत्मनेपदपक्षे स्फिट्टयेत स्फिट्टयेयातां स्फिट्टयेरन् स्फिट्टयेथाः स्फिट्टयेयाथां स्फिट्टयेध्वं स्फिट्टयेय स्फिट्टयेवहि स्फिट्टयेमहि। आशीर्लिङ्गिपरस्मैपदपक्षे स्फिट्यात् स्फिट्यास्तां स्फिट्यासुः स्फिट्याः स्फिट्यास्तं स्फिट्यास्ता स्फिट्यासं स्फिट्यास्व स्फिट्यास्म। आत्मनेपदपक्षे स्फिट्टयिषीष्ट स्फिट्टयिषीयास्तां स्फिट्टयिषीरन् स्फिट्टयिषीष्ठाः स्फिट्टयिषीयास्थां स्फिट्टयिषीध्वं स्फिट्टयिषीय स्फिट्टयिषीवहि स्फिट्टयिषीमहि। ततः लुङि अपिस्फिट्टत् अपिस्फिट्टताम् अपिस्फिट्टन् अपिस्फिट्टः अपिस्फिट्टतम् अपिस्फिट्टता अपिस्फिट्टम् अपिस्फिट्टाव अपिस्फिट्टाम। आत्मनेपदपक्षे अपिस्फिट्टता अपिस्फिट्टेताम् अपिस्फिट्टन्त अपिस्फिट्टथाः अपिस्फिट्टेथाम् अपिस्फिट्टध्वम् अपिस्फिट्टे अपिस्फिट्टावहि अपिस्फिट्टामहि। ततः लृङिपरस्मैपदपक्षे अस्फिट्टयिष्यत् अस्फिट्टयिष्यताम् अस्फिट्टयिष्यन् अस्फिट्टयिष्यः अस्फिट्टयिष्यतम् अस्फिट्टयिष्यत अस्फिट्टयिष्यन् अस्फिट्टयिष्याव अस्फिट्टयिष्याम। आत्मनेपदपक्षे अस्फिट्टयिष्यत अस्फिट्टयिष्येताम् अस्फिट्टयिष्यन्त अस्फिट्टयिष्यथाः अस्फिट्टयिष्येथाम् अस्फिट्टयिष्यध्वम् अस्फिट्टयिष्ये अस्फिट्टयिष्यावहि अस्फिट्टयिष्यामहि। तदनन्तरम् अग्रे भवति हिंसार्थकेषु एषु अन्तिमः चुबि इति अयम् इदित् वर्तते। अतः इदित् करणसामर्थ्यात् अत्र णिजभावपक्षे अपि रूपाणि द्रष्टव्यानि। अस्तु, तत्र लटिपरस्मैपदपक्षे
चुम्बति चुम्बयति चुम्बयतः चुम्बयन्ति चुम्बयसि चुम्बयथः चुम्बयथ चुम्बयामि चुम्बयावः चुम्बयामः। अर्थान्तरे अयं धातुः पूर्वं पठितः एव अस्ति। अत्र तु हिंसार्थः अस्ति। आत्मनेपदपक्षे चुम्बयते चुम्बयेते चुम्बयन्ते चुम्बयसे चुम्बयथे चुम्बयेथे चुम्बयध्वे चुम्बये चुम्बयावहे चुम्बयामहे। लिटि परस्मैपदपक्षे चुम्बयाञ्चकार चुम्बयाञ्चक्रतुः चुम्बयाञ्चक्रुः चुम्बयाञ्चकर्थ चुम्बयाञ्चकृद्धुः चुम्बयाञ्चक्र चुम्बयाञ्चकार चुम्बयाञ्चकर चुम्बयाञ्चकृव चुम्बयाञ्चकृम। ततः भुवः अनुप्रयोगे चुम्बयां बभूव चुम्बयां बभूवतुः चुम्बयां बभूवुः चुम्बयां बभूविथ चुम्बयां बभूवथुः चुम्बयां बभूव चुम्बयां बभूव चुम्बयां बभूविव चुम्बयां बभूविम। असः अनुप्रयोगे चुम्बयामास चुम्बयामासतुः चुम्बयामासुः चुम्बयामासिथ चुम्बयामासथुः चुम्बयामास चुम्बयामास चुम्बयामासिव चुम्बयामासिम। ततः आत्मनेपदपक्षे चुम्बयाञ्चक्रे चुम्बयाञ्चक्राते चुम्बयाञ्चक्रिरे चुम्बयाञ्चकृषे चुम्बयाञ्चक्राथे चुम्बयाञ्चकृड्वे चुम्बयाञ्चक्रे चुम्बयाञ्चकृवहे चुम्बयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे चुम्बयिता चुम्बयितारौ चुम्बयितारः चुम्बयितासि चुम्बयितास्थः चुम्बयितास्थ चुम्बयितास्मि चुम्बयितास्वः चुम्बयितास्मः। आत्मनेपदपक्षे चुम्बयिता चुम्बयितारौ चुम्बयितारः चुम्बयितासे चुम्बयितासाथे चुम्बयिताध्वे चुम्बयिताहे चुम्बयितास्वहे चुम्बयितास्महे। ततः लृटि परस्मैपदपक्षे चुम्बयिष्यति चुम्बयिष्यतः चुम्बयिष्यन्ति चुम्बयिष्यसि चुम्बयिष्यत्थः चुम्बयिष्यथ चुम्बयिष्यामि चुम्बयिष्यावः चुम्बयिष्यामः। आत्मनेपदपक्षे चुम्बयिष्यते चुम्बयिष्येते चुम्बयिष्यन्ते चुम्बयिष्यसे चुम्बयिष्येथे चुम्बयिष्यध्वे चुम्बयिष्ये चुम्बयिष्यावहे चुम्बयिष्यामहे। ततः लोटि परस्मैपदपक्षे चुम्बयतु चुम्बयतात् चुम्बयतं चुम्बयतां चुम्बयन्तु मध्यमपुरुषे चुम्बय चुम्बयतात् चुम्बयतं चुम्बयत चुम्बयानि चुम्बयाव चुम्बयाम। आत्मनेपदपक्षे चुम्बयतां चुम्बयेतां चुम्बयन्तां चुम्बयस्व चुम्बयेथां चुम्बयध्वं चुम्बयै चुम्बयावहै चुम्बयामहि। लङि परस्मैपदपक्षे अचुम्बयत् अचुम्बयताम् अचुम्बयन् अचुम्बयः अचुम्बयतम् अचुम्बयत अचुम्बयम् अचुम्बयाव अचुम्बयाम। आत्मनेपदपक्षे अचुम्बयत अचुम्बयेताम् अचुम्बयन्त अचुम्बयथाः अचुम्बयेथाम् अचुम्बयध्वम् अचुम्बये अचुम्बयावहि अचुम्बयामहि। ततः विधिलिङि परस्मैपदपक्षे चुम्बयेत् चुम्बयेतां चुम्बयेयुः चुम्बयेः चुम्बयेतं चुम्बयेत चुम्बयेयं चुम्बयेव चुम्बयेम। आत्मनेपदपक्षे चुम्बयेत चुम्बयेयातां चुम्बयेरन् चुम्बयेथाः चुम्बयेयाथां चुम्बयेध्वं चुम्बयेय चुम्बयेवहि चुम्बयेमहि। आत्मनेपदपक्षे चुम्ब्यात् चुम्ब्यास्तां चुम्ब्यासुः चुम्ब्याः चुम्ब्यास्तं चुम्ब्यास्ता चुम्ब्यासं चुम्ब्यासं चुम्ब्यास्म इति आश्लिङि परस्मैपदपक्षे। आत्मनेपदपक्षे चुम्बयिषीष्ट चुम्बयिषीयास्तां चुम्बयिषीरन् चुम्बयिषीष्ठाः चुम्बयिषीयास्तां चुम्बयिषीढ्वन् चुम्बयिषीय चुम्बयिषीवहि चुम्बयिषीमहि। ततः लुङि परस्मैपदपक्षे अचुचुम्बत् अचुचुम्बताम् अचुचुम्बन् अचुचुम्बः अचुचुम्बतम् अचुचुम्बत अचुचुम्बम् अचुचुम्बाव अचुचुम्बाम। आत्मनेपदपक्षे अचुचुम्बत अचुचुम्बेताम् अचुचुम्बन्त अचुचुम्बथाः अचुचुम्बेथाम् अचुचुम्बध्वम् अचुचुम्बे अचुचुम्बावहि अचुचुम्बामहि। लृङि परस्मैपदपक्षे अचुम्बयिष्यत् अचुम्बयिष्यताम् अचुम्बयिष्यन् अचुम्बयिष्यः अचुम्बयिष्यतम् अचुम्बयिष्यत अचुम्बयिष्यम् अचुम्बयिष्याव अचुम्बयिष्याम। आत्मनेपदपक्षे अचुम्बयिष्यत अचुम्बयिष्येताम् अचुम्बयिष्यन्त अचुम्बयिष्यथाः अचुम्बयिष्येथाम् अचुम्बयिष्यध्वम् अचुम्बयिष्ये अचुम्बयिष्यावहि अचुम्बयिष्यामहि। तदनन्तरम् अग्रे भवति पूलसङ्घाते इति।
पुलसङ्घाते एवम् अत्र अग्रे कथयति पूर्ण इत्येके पुण इत्यन्ये एवं रीत्या पाठभेदाः दृश्यन्ते। अत्र पुलसङ्घातेति लघुपदगुणः णिचि परतः द्रष्टव्यः। अतः लटिपरस्मैपदपक्षे परन्तु अस्माभिः चुबि इत्य गतधातोः णिजरहितानि अपि रूपाणि भवन्ति खलु। अतः कथं रूपाणि लटि चुम्बति चुम्बतः चुम्बन्ति चुम्बसि चुम्बथः चुम्बथः चुम्बामि चुम्बावः चुम्बामः लिटि चुचुम्ब चुचुम्बतुः चुचुम्बुः चुचुम्बिथ चुचुम्बथुः चुचुम्ब चुचुम्ब चुचुम्बिव चुचुम्बिम लुटि चुम्बिता चुम्बितारौ चुम्बितारः चुम्बितासि चुम्बितास्थः चुम्बितास्था चुम्बितास्मि चुम्बितास्वः चुम्बितास्मः लृटि चुम्बिष्यति चुम्बिष्यतः चुम्बिष्यन्ति चुम्बिष्यसि चुम्बिष्यथः चुम्बिष्यथा चुम्बिष्यामि चुम्बिष्यावः चुम्बिष्यामः लोटि चुम्बतु चुम्बतात् चुम्बतां चुम्बन्तु चुम्ब चुम्बतात् चुम्बतं चुम्बता चुम्बानि चुम्बाव चुम्बाम लङि अचुम्बत् अचुम्बताम् अचुम्बन् अचुम्बः अचुम्बतम् अचुम्बत अचुम्बम् अचुम्बाव अचुम्बाम विधिलिङि चुम्बेत् चुम्बेतां चुम्बेयुः चुम्बेः चुम्बेतं चुम्बेत चुम्बेयं चुम्बेव चुम्बेम आशिलिङि चुम्ब्यात् चुम्ब्यास्तां चुम्ब्यासुः चुम्ब्याः चुम्ब्यास्तं चुम्ब्यास्ता चुम्ब्यासं चुम्ब्यास्व चुम्ब्यास्म लुङि अचुम्बत् अचुम्बताम् अचुम्बन् नैव अचुम्बीत् अचुम्बिष्टाम् अचुम्बिषुः अचुम्बीः अचुम्बिष्टम् अचुम्बिष्टा अचुम्बिषम् अचुम्बिष्व अचुम्बिष्म लृङि अचुम्बिष्यत् अचुम्बिष्यताम् अचुम्बिष्यन् अचुम्बिष्यः अचुम्बिष्यतम् अचुम्बिष्यत अचुम्बिष्यम् अचुम्बिष्याव अचुम्बिष्याम। अधुना पुलसङ्घाते इति धातोः रूपाणि कथयामः। लघुपदगुणः द्रष्टव्यः। अतः लटिपरस्मैपदपक्षे पोलयति पोलयतः पोलयन्ति पोलयसि पोलयथः पोलयथ पोलयामि पोलयावः पोलयामः। आत्मनेपदपक्षे पोलयते पोलयेते पोलयन्ते पोलयसे पोलयेथे पोलयध्वे पोलये पोलयावहे पोलयामहे। ततः लिटिपरस्मैपदपक्षे पोलयाञ्चकार पोलयाञ्चक्रतुः पोलयाञ्चक्रुः पोलयान् चकर्थ पोलयाञ्चक्रथुः पोलयाञ्चक्र पोलयाञ्चकार पोलयाञ्चकर पोलयाञ्चकृव पोलयाञ्चकृम। भुवः अनुप्रयोगे पोलयां बभूव पोलयां बभूवतुः पोलयां बभूवुः पोलयां बभूविथ पोलयां बभूवथुः पोलयां बभूव पोलयां बभूव पोलयां बभूविव पोलयां बभूविम। असः अनुप्रयोगे पोलयामास पोलयामासतुः पोलयामासुः पोलयामासिथ पोलयामासथुः पोलयामास पोलयामास पोलयामासिव पोलयामासिम। आत्मनेपदपक्षे पोलयाञ्चक्रे पोलयाञ्चक्राते पोलयाञ्चक्रिरे पोलयाञ्चकृषे पोलयाञ्चक्राथे पोलयाञ्चकृढ्वे पोलयाञ्चक्रे पोलयाञ्चकृवहे पोलयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे पोलयिता पोलयितारौ पोलयितारः पोलयितासि पोलयितास्थः पोलयितास्थ पोलयितास्मि पोलयितास्वः पोलयितास्मः। आत्मनेपदपक्षे पोलयिता पोलयितारौ पोलयितारः पोलयितासे पोलयितासाथे पोलयिताध्वे पोलयिताहे पोलयितास्वहे पोलयितास्महे। लृटिपरस्मैपदपक्षे पोलयिष्यति पोलयिष्यतः पोलयिष्यन्ति पोलयिष्यसि पोलयिष्यथः पोलयिष्यथ पोलयिष्यामि पोलयिष्यावः पोलयिष्यामः। आत्मनेपदपक्षे पोलयिष्यते पोलयिष्येते पोलयिष्यन्ते पोलयिष्यसे पोलयिष्येथे पोलयिष्यध्वे पोलयिष्ये पोलयिष्यावहे पोलयिष्यामहे। ततः लोटिपरस्मैपदपक्षे पोलयतु पोलयतात् पोलयतां पोलयन्तु पोलय पोलयतात् पोलयतं पोलयत पोलयानि पोलयाव पोलयाम। आत्मनेपदपक्षे पोलयतां पोलयेतां पोलयन्तां
पोलयस्व पोलयेथां पोलयध्वं पोलयै पोलयावहै पोलयामहै। लङि परस्मैपदपक्षे अपोलयत् अपोलयताम् अपोलयन् अपोलयः अपोलयतम् अपोलयत अपोलयम् अपोलयाव अपोलयाम। आत्मनेपदपक्षे अपोलयत अपोलयेताम् अपोलयन्त अपोलयथाः अपोलयेथाम् अपोलयध्वम् अपोलये अपोलयावहि अपोलयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे पोलयेत् पोलयेतां पोलयेयुः पोलयेः पोलयेतं पोलयेत पोलयेयं पोलयेव पोलयेम। आत्मनेपदपक्षे पोलयेत पोलयेयातां पोलयेरन् पोलयेथाः पोलयेयाथां पोलयेध्वं पोलयेय पोलयेवहि पोलयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे पोल्यात् पोल्यास्तां पोल्यासुः पोल्याः पोल्यास्तं पोल्यास्त पोल्यासं पोल्यास्व पोल्यास्म। आत्मनेपदपक्षे पोलयिषीष्ट पोलयिषीयास्तां पोलयिषीरन् पोलयिषीष्ठाः पोलयिषीयास्थां पोलयिषीढ्वं पोलयिषीय पोलयिषीवहि पोलयिषीमहि। ततः लुङि परस्मैपदपक्षे अपूपुलत् अपूपुलताम् अपूपुलन् अपूपुलः अपूपुलतम् अपूपुलत अपूपुलम् अपूपुलाव अपूपुलाम। आत्मनेपदपक्षे अपूपुलत अपूपुलेताम् अपूपुलन्त अपूपुलथाः अपूपुलेथाम् अपूपुलध्वम् अपूपुले अपूपुलावहि अपूपुलामहि। लृङि परस्मैपदपक्षे अपोलयिष्यत् अपोलयिष्यताम् अपोलयिष्यन् अपोलयिष्यः अपोलयिष्यतम् अपोलयिष्यत अपोलयिष्यम् अपोलयिष्याव अपोलयिष्याम। आत्मनेपदपक्षे अपोलयिष्यत अपोलयिष्येताम् अपोलयिष्यन्त अपोलयिष्यथाः अपोलयिष्येथाम् अपोलयिष्यध्वम् अपोलयिष्ये अपोलयिष्यावहि अपोलयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे उक्तं पूर्ण इत्येके नाम एतमेव सङ्घातार्थकं धातुं केचन पूर्ण इति रूपेणापि अत्र पठन्ति। तथा चेत् रूपाणि लटि परस्मैपदे पूर्णयति पूर्णयतः पूर्णयन्ति पूर्णयसि पूर्णयथः पूर्णयथ पूर्णयामि पूर्णयावः पूर्णयामः। आत्मनेपदपक्षे पूर्णयेते पूर्णयते पूर्णयेते पूर्णयन्ते पूर्णयसे पूर्णयेथे पूर्णयध्वे पूर्णये पूर्णयावहे पूर्णयामहे। लिटि परस्मैपदपक्षे पूर्णयाञ्चकार पूर्णयाञ्चक्रतुः पूर्णयाञ्चक्रुः पूर्णयाञ्चकर्थ पूर्णयाञ्चक्रतुः पूर्णयाञ्चक्र पूर्णयाञ्चकार पूर्णयाञ्चकर पूर्णयाञ्चकृव पूर्णयाञ्चकृम। भुवः अनुप्रयोगे पूर्णयां बभूव पूर्णयां बभूवतुः पूर्णयां बभूवुः पूर्णयां बभूविथ पूर्णयां बभूवथुः पूर्णयां बभूव पूर्णयां बभूव पूर्णयां बभूविव पूर्णयां बभूविम। असः अनुप्रयोगे पूर्णयामास पूर्णयामासतुः पूर्णयामासुः पूर्णयामासिथ पूर्णयामासथुः पूर्णयामास पूर्णयामास पूर्णयामासिव पूर्णयामासिम। आत्मनेपदपक्षे पूर्णयाञ्चक्रे पूर्णयाञ्चक्राते पूर्णयाञ्चक्रिरे पूर्णयाञ्चकृषे पूर्णयाञ्चक्राथे पूर्णयाञ्चकृध्वे पूर्णयाञ्चक्रे पूर्णयाञ्चकृवहे पूर्णयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे पूर्णयिता पूर्णयितारौ पूर्णयितारः पूर्णयितासि पूर्णयितास्थः पूर्णयितास्थ पूर्णयितास्मि पूर्णयितास्वः पूर्णयितास्मः। आत्मनेपदपक्षे पूर्णयिता पूर्णयितारौ पूर्णयितारः पूर्णयितासे पूर्णयितासाथे पूर्णयिताध्वे पूर्णयिताहे पूर्णयितास्वहे पूर्णयितास्महे। लृटि परस्मैपदपक्षे पूर्णयिष्यति पूर्णयिष्यतः पूर्णयिष्यन्ति पूर्णयिष्यसि पूर्णयिष्यत्थः पूर्णयिष्यथ पूर्णयिष्यामि पूर्णयिष्यावः पूर्णयिष्यामः। आत्मनेपदपक्षे पूर्णयिष्यते पूर्णयिष्येते पूर्णयिष्यन्ते पूर्णयिष्यसे पूर्णयिष्येथे पूर्णयिष्यध्वे
पूर्णयिष्ये पूर्णयिष्यावहे पूर्णयिष्यामहे। लोटि परस्मैपदपक्षे पूर्णयतु पूर्णयतात् पूर्णयतां पूर्णयन्तु पूर्णय पूर्णयतात् पूर्णयतं पूर्णयत पूर्णयानि पूर्णयाव पूर्णयाम। आत्मनेपदपक्षे पूर्णयतां पूर्णयेतां पूर्णयन्तां पूर्णयस्व पूर्णयेथां पूर्णयध्वं पूर्णयै पूर्णयावहै पूर्णयामहै। लङि परस्मैपदपक्षे अपूर्णयत् अपूर्णयताम् अपूर्णयन् अपूर्णयः अपूर्णयतम् अपूर्णयत अपूर्णयम् अपूर्णयाव अपूर्णयाम। आत्मनेपदपक्षे अपूर्णयत अपूर्णयेताम् अपूर्णयन्त अपूर्णयथाः अपूर्णयेथाम् अपूर्णयध्वम् अपूर्णये अपूर्णयावहि अपूर्णयामहि। ततः विधिलिङि परस्मैपदपक्षे पूर्णयेत् पूर्णयेतां पूर्णयेयुः पूर्णयेः पूर्णयेतं पूर्णयेत पूर्णयेयं पूर्णयेव पूर्णयेम। आत्मनेपदपक्षे पूर्णयेत पूर्णयेयातां पूर्णयेरन् पूर्णयेथाः पूर्णयेयाथां पूर्णयेध्वं पूर्णयेय पूर्णयेवहि पूर्णयेमहि। तदनन्तरम् आशीलिङि परस्मैपदपक्षे पूर्ण्यात् पूर्ण्यास्तां पूर्ण्यासुः पूर्ण्याः पूर्ण्यास्तं पूर्ण्यास्त पूर्ण्यासं पूर्ण्यास्व पूर्ण्यास्म। आत्मनेपदपक्षे पूर्णैषीष्ट पूर्णैषीयास्तां पूर्णैषीरन् पूर्णैषीष्ठाः पूर्णैषीयास्तां पूर्णैषीध्वं पूर्णैषीय पूर्णैषीवहि पूर्णैषीमहि। ततः लुङि परस्मैपदपक्षे अपुपूर्णत् अपुपूर्णताम् अपुपूर्णन् अपुपूर्णः अपुपूर्णतम् अपुपूर्णत अपुपूर्णम् अपुपूर्णाव अपुपूर्णाम। आत्मनेपदपक्षे अपुपूर्णता अपुपूर्णेताम् अपुपूर्णन्त अपुपूर्णथाः अपुपूर्णेथाम् अपुपूर्णध्वम् अपुपूर्णे अपुपूर्णावहि अपुपूर्णामहि। लृङि परस्मैपदपक्षे अपूर्णयिष्यत् अपूर्णयिष्येताम् अपूर्णयिष्यन्त अपूर्णयिष्यथाः अपूर्णयिष्येथाम् अपूर्णयिष्यध्वम् अपूर्णयिष्ये अपूर्णयिष्यावहि अपूर्णयिष्यामहि। आत्मनेपदपक्षे अपूर्णयिष्यत अपूर्णयिष्येताम् अपूर्णयिष्यन्त अपूर्णयिष्यथाः अपूर्णयिष्येथाम् अपूर्णयिष्यध्वम् अपूर्णयिष्ये अपूर्णयिष्यावहि अपूर्णयिष्यामहि इति एवं रूपाणि अत्र भवन्ति। केचन अत्र एतं धातुं पुण इति रूपेण पठन्ति। एवं खलु। तथा चेत् पुण णिच् अणिच् परतः तत्र पोणयति इति स्यात् खलु, परन्तु लघुपदगुणः स्यादेव किल। चस्य अनुवर्तनं तु तत्र नाम चस्य अनुवर्तनं तु नाम मित्वार्थं यत् तत्र चकारग्रहणं कृतमस्ति तत्तु चियं यावदेव खलु आसीत्, अथवा सर्वत्र आसीत्। किं पठितमासीत्, कः सिद्धान्तः आसीत्? तत्र चान्मित् यमपरिवेषणे चान्मित् इत्युक्तं खलु। तदनन्तरं तत्र सत्यं चियं यावदेव मित्वविषयः आसीत्। अतः अत्र तु लघुपदगुणे सति ओकारस्य श्रवणं स्यादेव खलु। अतः लटिपरस्मैपदपक्षे पोणयति पोणयतः पोणयन्ति पोणयतः पोणयसि पोणयथः पोणयथ पोणयामि पोणयावः पोणयामः। आत्मनेपदपक्षे पोणयते पोणयेते पोणयन्ते पोणयसे पोणयेथे पोणयध्वे पोणये पोणयावहे पोणयामहे। लिटिपरस्मैपदपक्षे पोणयान् चकार पोणयान् चक्रतुः पोणयान् चक्रुः पोणयान् चकर्थ पोणयान् चक्रतुः पोणयान् चक्र
पोणयान् चकार पोणयान् चकर पोणयान् चक्रुव पोणयान् चक्रुम भुवः अनुप्रयोगे पोणयां बभूव पोणयां बभूवतुः पोणयां बभूवुः पोणयां बभूविथ पोणयां बभूवत्थुः पोणयां बभूव पोणयां बभूव पोणयां बभूविव पोणयां बभूविम असः अनुप्रयोगे पोणयामास पोणयामासतुः पोणयामासुः पोणयामासिथ पोणयामासतुः पोणयामास पोणयामासिव पोणयामास पोणयामासिव पोणयामासिम आत्मनेपदपक्षे पोणयान् चकार पोणयान् चक्रतुः पोणयान् चक्रुः पोणयान् चकर नैव पोणयान् चकर्थ पोणयान् चक्रतुः नैव आत्मनेपदपक्षे वक्तव्यानि खलु पोणयान् चक्रे पोणयान् चक्राते पोणयान् चक्रिरे पोणयान् चक्रिषे पोणयान् चक्राथे पोणयान् चक्रिड्वे पोणयान् चक्रे पोणयान् चक्रिवहे पोणयान् चक्रिमहे तदनन्तरं तत्र भुवः अनुप्रयोगे पोणया नैव जातं लिटि जाता निरूपाणि लुटि परस्मैपदपक्षे पोणयिता पोणयितारौ पोणयितारः पोणयितासि पोणयितास्थः पोणयितास्थ पोणयितास्मि पोणयितास्वः पोणयितास्मः आत्मनेपदपक्षे लुटि पोणयिता पोणयितारौ पोणयितारः पोणयितासे पोणयितासाथे पोणयिताध्वे पोणयिताहे पोणयितास्वहे पोणयितास्महे लृडि परस्मैपदपक्षे पोणयिष्यति पोणयिष्यतः पोणयिष्यन्ति पोणयिष्यसि पोणयिष्यत्थः पोणयिष्यथ पोणयिष्यामि पोणयिष्यावः पोणयिष्यामः आत्मनेपदपक्षे पोणयिष्यते पोणयिष्येते पोणयिष्यन्ते पोणयिष्यसे पोणयिष्येथे पोणयिष्यध्वे पोणयिष्ये पोणयिष्यावहे पोणयिष्यामहे लोटि परस्मैपदपक्षे पोणयतु पोणयतात् पोणयतां पोणयन्तु पोणय पोणयतात् पोणयतं पोणयत पोणयानि पोणयाव पोणयाम आत्मनेपदपक्षे पोणयतां पोणयेतां पोणयन्तां पोणयस्व पोणयेथां पोणयध्वं पोणयै पोणयावहै पोणयामहै लङि परस्मैपदपक्षे अपोणयत् अपोणयताम् अपोणयन् अपोणयः अपोणयतम् अपोणयत अपोणयम् अपोणयाव अपोणयाम आत्मनेपदपक्षे अपोणयत अपोणयेताम् अपोणयन्त अपोणयथाः अपोणयेथाम् अपोणयध्वम् अपोणये अपोणयावहि अपोणयामहि विधिलिङि परस्मैपदपक्षे पोणयेत् पोणयेतां पोणयेयुः पोणयेः पोणयेतं पोणयेत पोणयेयं पोणयेव पोणयेम आत्मनेपदपक्षे पोणयेत पोणयेयातां पोणयेरन् पोणयेथाः पोणयेयाथां पोणयेध्वं पोणयेय पोणयेवहि पोणयेमहि आशीलिङि परस्मैपदपक्षे पोण्यात् पोण्यास्तां पोण्यासुः पोण्याः पोण्यास्तं पोण्यास्त पोण्यासं पोण्यास्व पोण्यास्म आत्मनेपदपक्षे पोणयिषीष्ट पोणयिषीयास्तां पोणयिषीरन् पोणयिषीष्ठाः पोणयिषीयास्थां पोणयिषीढ्वं पोणयिषीय पोणयिषीवहि पोणयिषीमहि तदनन्तरं लुङि परस्मैपदपक्षे अपूपुणत् अपूपुणेताम् अपूपुणन् अपूपुणः अपूपुणे अपूपुणः नैव पुनः वदामि अपूपुणत् अपूपुणताम् अपूपुणन् अपूपुणः अपूपुणतम् अपूपुणत अपूपुणम् अपूपुणाव अपूपुणाम आत्मनेपदपक्षे अपूपुणत अपूपुणेताम् अपूपुणन्त अपूपुणथाः अपूपुणेथाम् अपूपुणध्वम् अपूपुणे अपूपुणावहि अपूपुणामहि लृङि परस्मैपदपक्षे अपोणयिष्यत् अपोणयिष्यताम् अपोणयिष्यन् अपोणयिष्यः अपोणयिष्यतम् अपोणयिष्यत अपोणयिष्यम् अपोणयिष्याव अपोणयिष्याम आत्मनेपदपक्षे अपोणयिष्यत अपोणयिष्येताम् अपोणयिष्यन्त अपोणयिष्यथाः अपोणयिष्येथाम् अपोणयिष्यध्वम् अपोणयिष्ये अपोणयिष्यावहि अपोणयिष्यामहि ततः पुंस अभिवर्धने इति अग्रे धातुः भवति
अस्य ण्यन्तः पुंसि इति धातुः सिद्धः भवति। अतः लटि परस्मैपदपक्षे पुंसयति पुंसयतः पुंसयन्ति पुंसयसि पुंसयत्थः पुंसयथ पुंसयामि पुंसयावः पुंसयामः। अत्र च उकारः लघुपदगुणं न प्राप्नोति, यतोहि उकारः उपधा एव नास्ति, उपधा तु अनुस्वारः अस्ति। अस्तु, आत्मनेपदपक्षे पुंसयते पुंसयेते पुंसयन्ते पुंसयसे पुंसयेथे पुंसयध्वे पुंसये पुंसयावहे पुंसयामहे। ततः लीटि परस्मैपदपक्षे पुंसयाञ्चकार पुंसयाञ्चक्रतुः पुंसयाञ्चक्रुः पुंसयाञ्चकर्थ पुंसयाञ्चक्रतुः पुंसयाञ्चक्र पुंसयाञ्चकार पुंसयाञ्चकर पुंसयाञ्चकृव पुंसयाञ्चकृमभुवः अनुप्रयोगे पुंसयां बभूव पुंसयां बभूवतुः पुंसयां बभूवुः पुंसयां बभूविथ पुंसयां बभूवत्थुः पुंसयां बभूव पुंसयां बभूव पुंसयां बभूविव पुंसयां बभूविम। असः अनुप्रयोगे पुंसयामास पुंसयामासतुः पुंसयामासुः पुंसयामासिथ पुंसयामासत्थुः पुंसयामास पुंसयामास पुंसयामासिव पुंसयामासिम। लुटि परस्मैपदपक्षे पुंसयिता पुंसयितारौ पुंसयितारः पुंसयितासि पुंसयितास्थः पुंसयितास्थ पुंसयितास्मि पुंसयितास्वः पुंसयितास्मः। आत्मनेपदपक्षे पुंसयिता पुंसयितारौ पुंसयितारः पुंसयितासे पुंसयितासाथे पुंसयिताध्वे पुंसयिताहे पुंसयितास्वहे पुंसयितास्महे। लृटि परस्मैपदपक्षे पुंसयिष्यति पुंसयिष्यतः पुंसयिष्यन्ति पुंसयिष्यसि पुंसयिष्यत्थः पुंसयिष्यथ पुंसयिष्यामि पुंसयिष्यावः पुंसयिष्यामः। आत्मनेपदपक्षे पुंसयिष्यते पुंसयिष्येते पुंसयिष्यन्ते पुंसयिष्यसे पुंसयिष्येथे पुंसयिष्यध्वे पुंसयिष्ये पुंसयिष्यावहे पुंसयिष्यामहे। ततः लोटि परस्मैपदपक्षे पुंसयतु पुंसयतात् पुंसयतां पुंसयन्तु पुंसय पुंसयतं पुंसय पुंसयतात् पुंसयतं पुंसयता पुंसयानि पुंसयाव पुंसयाम। आत्मनेपदपक्षे पुंसयतां पुंसयेतां पुंसयन्तां पुंसयस्व पुंसयेथां पुंसयध्वं पुंसयै पुंसयावहै पुंसयामहि। लङि परस्मैपदपक्षे अपुंसयत् अपुंसयेत अपुंसयत् अपुंसयताम् अपुंसयन् अपुंसयः अपुंसयः अपुंसयेथाम् अपुंसयः अपुंसयेथाम् अपुंसयध्वम् इति मध्यमपुरुषः। अपुंसयम् नैव मया परस्मैपदपक्षे खलु उच्यमानानि सन्ति। अस्तु, पुनः वदामि, भ्रान्तः जातः आसम्। अपुंसयत् अपुंसयताम् अपुंसयन् अपुंसयः अपुंसयतम् अपुंसयता अपुंसयम् अपुंसयाव अपुंसयाम। आत्मनेपदपक्षे अपुंसयता अपुंसयेताम् अपुंसयन्त अपुंसयथाः अपुंसयेथाम् अपुंसयध्वम् अपुंसये अपुंसयावहि अपुंसयामहि। ततः विधिलिङि परस्मैपदपक्षे पुंसयेत् पुंसयेतां पुंसयेयुः पुंसयेः पुंसयेतं पुंसयेत पुंसयेयं पुंसयेव पुंसयेम। आत्मनेपदपक्षे पुंसयेत पुंसयेयातां पुंसयेरन् पुंसयेथाः पुंसयेयाथां पुंसयेध्वं पुंसयेय पुंसयेवहि पुंसयेमहि। आशीलिङि परस्मैपदपक्षे पुंस्यात् पुंस्यास्तां पुंस्यासुः पुंस्याः पुंस्यास्तं पुंस्यास्त पुंस्यासं पुंस्यास्व पुंस्यास्म। आत्मनेपदपक्षे पुंसयिषीष्ट पुंसयिषीयास्तां पुंसयिषीरन् पुंसयिषीष्ठाः पुंसयिषीयास्थां पुंसयिषीढ्वं पुंसयिषीय पुंसयिषीवहि पुंसयिषीमहि। ततः लुङि परस्मैपदपक्षे अपुपुंसत् अपुपुंसताम् अपुपुंसन् अपुपुंसः अपुपुंसतम् अपुपुंसत अपुपुंसम् अपुपुंसाव अपुपुंसाम। आत्मनेपदपक्षे अपुपुंसत अपुपुंसेताम् अपुपुंसन्त अपुपुंसथाः अपुपुंसेथाम् अपुपुंसध्वम् अपुपुंसे अपुपुंसावहि अपुपुंसामहि। लृङि परस्मैपदपक्षे अपुंसयिष्यत् अपुंसयिष्यताम् अपुंसयिष्यन् अपुंसयिष्यः अपुंसयिष्यतम् अपुंसयिष्यत अपुंसयिष्यम् अपुंसयिष्याव अपुंसयिष्याम। आत्मनेपदपक्षे
अपुंसयिष्यत अपुंसयिष्येताम् अपुंसयिष्यन्त अपुंसयिष्यथाः अपुंसयिष्येथाम् अपुंसयिष्यध्वम् अपुंसयिष्ये अपुंसयिष्यावहि अपुंसयिष्यामहि इति एतद्धातोः रूपाणि भवन्ति। अद्यतनपाठे तावत् एतावानेव भागः अस्माभिः अत्र उक्तः। अग्रिमे पाठे पुनः उपस्थिताः भवामः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे 15 एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।